ओम श्री गणेशाय नमः। श्री शनैश्चर स्तोत्र। कोणोन्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च
धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकमस्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतो प्रसीदति कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्।
कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य महात्म्या द्राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्र मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद् गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकमस्तोत्रं केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः
कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रेतः संसार जनतारकः। कोटपर्वत दुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकमस्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन
तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्त्य सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधार्ग्यजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकमस्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ
केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद
सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च
यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य महात्म्या द्राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकमस्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदम् ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात्
गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चर कृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रेतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्र। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकमस्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुक्तधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत् कोणोऽन्तको रौद्रयमोऽथ बभ्रुः
कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरानरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजो साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कोटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहुः रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च अन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्या द्राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रीयतां मम। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैके महाक्रूराः
सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम 12 स्तोत्रम् केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति कुलुक्थधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं स्तोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतमये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्।